ओडगु द्वादश स्कंदः अतैकादशोऽध्यायः 11th chapter रागं भूपालम् शौनक उवाच अतेवम् अर्थम् अपृच्छामः भवन्तं बहुवित्तमम् समस्ततन्त्रराधान्ते भवान् भागवत तत्त्ववित् तान्त्रिकाः परिचर्यायां केवलस्य श्रियः पतेः अंगोपांगायुधा कल्पं कल्पयन्ति यथा च यैः तन्नो वर्णय भद्रं ते क्रियायोगं बुभुत्सता येन क्रिया नैपुणेन अमर्त्यः यायाद् अमर्त्यता सूत उवाच नमस्कृत्य गुरून् वक्ष्ये विभूतिः वैष्णवीरपि याः प्रोक्ता वेदतन्त्राभ्याम् आचार्यैः पद्मजादिभिः मायादीनवभिस्तत्त्वैः सविकारमयो विराट निर्मितो दृश्यते यत्र सचित्के भुवनत्रयम् एतद्वैः पौरुषं रूपं भूपादौ द्यौ शिरो नभः नाभिस्तूर्योक्षिरीनासे वायुः कर्णौ दिशः प्रभोः प्रजापतिः प्रजननम् अपानो मृत्युरीशितुः तद्बाहवो लोकपाला मनसः चन्द्रो भ्रुवौ यमः लज्जोत्तरोधरो लोभहानन्दाद्योत्स्ना स्मयो भ्रमः रोमाणि भूरुहा भूम्नः मेघा पुरुषमूर्धजाः यावानयं वै पुरुषः यावत्या संस्थयामितः तावानसौ अपि महापुरुषो लोकसंस्थया कौस्तुभव्यपदेशेन स्वात्मज्योतिर्बिभर्त्यजः तत्प्रभा व्यापिनी साक्षात् श्रीवत्सम् उरसा विभुः स्वमाया वनमालाख्यां नानागुणमयीं ददते वासः छन्दोमयं पीतं ब्रह्मसूत्रं त्रिवृत्स्वरं विभर्ति साङ्ख्यं योगं च देवो मकरकुण्डले मौलिं पदं पारमेष्ट्यं सर्वलोकाभयङ्करम् अव्याकृतमनन्ताख्यम् आसनं यद् अधिष्ठितः धर्मज्ञानादिभिर्युक्तं सत्त्वं पद्ममिहोच्यते ओजस्सहो बलयुधं मुख्यतत्त्वं गदां ददते अपां तत्त्वं दरवरं तेजः तत्त्वं सुदर्शनम् नभो निभं नभस्तत्त्वम् असिं शर्मतमोमयम् कालरूपं धनुषार्गं तथा का कर्मं मये शुधिम् इन्द्रियाणि शराणाहुः आकूतिरस्य स्यन्दनम् तन्मात्राणि अस्याभिव्यक्तं मुद्रयार्थक्रियात्मता मण्डलं देवयजनं दीक्षा संस्कार आत्मनः परिचर्या भगवत आत्मनः दुरितक्षयः भगवान् भगशब्दार्थं नीलाकमलमुद्वहन् धर्मं यशश्च भगवान् चामरव्यजने भजत आतपत्रं तु वैकुण्ठं द्विजाधामा कुतो वयं त्रिविद्वेद सुपर्णाख्यः यज्ञं वहति पूरुषम् अनपायिनी भगवती श्रीः साक्षात् आत्मनो हरेः विश्वक्सेनः तन्त्रमूर्तिः विदितः पार्षदाधिपः नन्दादयोष्टौ द्वाहास्ताश्च धेनिमाद्या हरेर्गुणाः वासुदेवः सङ्कर्षणः प्रद्युम्नः पुरुषः स्वयम् अनिरुद्ध इति ब्रह्मण्य मूर्तिव्यूहो विधीयते स विश्वस्तैजसः प्रख्यः तुरीय इति वृत्तिभिः अर्थेन्द्रियाशय ज्ञानैः भगवान् परिभाव्यते अंगोपांगायुधा कल्पैः भगवान् तच्चतुष्टयम् विभर्तिस्म चतुर्मूर्तिः भगवान् हरिरीश्वरः द्विज ऋषभस एष ब्रह्मयोनिस्वयं नृग स्वमहिमम् अपरिपूर्णो मायया च स्वयेतत् सृजति हरति पाप्तीत्याख्ययानावृतक्षः विवृत इव निरुक्तः तत्परैः आत्मलभ्यः श्रीकृष्ण कृष्ण सख वृष्टिऋषभावनिदृग राजवंशदहनानपवर्गवीर्य गोविन्द गोपवनिता व्रजभृत्यगीततीर्थश्रवः श्रवणमङ्गल पाहि भृत्यान् यैदं कल्प उत्थाय महापुरुषलक्षणं तच्चित्तः प्रयतो जप्त्वा ब्रह्मवेद गुहाश्रयम् शौनक उवाच
शुको यदाह भगवान् श्रुराताय शृण्वते सौरो गणो मासी मासी नानावसति सप्तकः तेषां नामानि कर्माणि संयुक्तानाम् अधीश्वरैः ब्रूहि न श्रद्धदानानां योगं सूर्यात्मनो हरेः सूत उवाच अनादि अविद्यया विष्णोः आत्मनः सर्वदेहिनां निर्मितः लोकतन्त्रोऽयं लोकेषु परिवर्तते एक एव हि लोकानां सूर्य आत्मादिकृत् हरिः सर्ववेदक्रियामूलं ऋषिभिः बहुदोदितः कालः देशक्रियाकर्ता करणं कार्यमागमः द्रव्यं फलमिति ब्रह्मण् नवदोक्तो जया हरिः मद्वादिषु द्वादशसु भगवान् कालरूपदृक् लोकतन्त्राय चरति पृथक् द्वादशभिर्गणैः धाता कृतस्थली हेतिः वासुके रथकृन्मुने पुलस्त्यः तुम्बुरिति मधुमासं नयन्त्यवि अर्यमा पुलहोतौजा प्रहेते पुञ्जिकस्थली नारदः कच्छनीरश्च नयन्त्येते स्म माधवं मित्रोऽत्रि पौरुषेयोऽथ तक्षको मेनका अहाः रतस्मनैतिह्येते शुक्रमासं नयन्त्यवि वसिष्ठो वरुणो रम्भा सहजन्यस्तथा उहुः शुक्रः चित्रस्वनश्चैव शुचिमासं नयन्त्यवि इन्द्रो विश्वावशश्रोता एलावत्रस्तदाङ्गिराः प्रम्लोचा राक्षसो वर्यः नभो मासं नयन्त्यमि विवस्वानुग्रहसेनश्च व्याघ्र आसारणो भृगुः अनुम्लोचा शङ्खपालः नभस्याख्यं नयन्त्यमि पूषा धनञ्जयो वादः सुषेण सुरुचिस्तदा कृताची गौतमश्चेति तपो मासं नयन्त्यमि क्रतुर्वर्चा भरद्वाजः पर्जन्यस्येनजित् तथा विश्व ऐरावतश्चैव तपस्याख्यं नयन्त्यमि अदांशुः कश्यपस्ताक्ष्य ऋतसेनस्ततोर्वशे विद्युच्चतुर्महाशङ्कः स होमासं नयन्त्यमि भगस्पूर्चोरिष्टनेमि ऊर्ण अरिष्टनेमिः ऊर्ण आयुश्च पञ्चमः कर्कोटकः पूर्वचित्तिः पुष्यमासं नयन्त्यमि त्वष्टार्चीकतनयः कम्बलश्च तिलोत्तमा ब्रह्मापेतोत शतचित् धृतराष्ट्रैशम्बराः विष्णुरश्वतरोरम्भा सूर्यवश्चाश्चै सत्यजित् विश्वामित्रः वखापेत ऊर्जमासं नयन्त्यमि एता भगवतो विष्णोः आदित्यस्य विभूतयः स्मरतायां सन्दयो नृणान् हरन्ति हंहो दिने दिने द्वादशस्वपि मासेषु देवोऽसौ षड्भिरस्य वै चरन् समन्तात् तनुते परत्रेह च सन्मतिं सामर्ग्यजुर्विस्तल्लिङ्गैः ऋषयः संस्तुवत्यमुं गन्धर्वास्तं प्रगायन्ति नृत्यन्ति अप्सरसो ग्रदः उन्नह्यन्ति रथं नागा ग्रामण्यो रथयोजकाः चोदयन्ति रथं पृष्ठे नैऋता बलशालिनः बालकिल्या सहस्राणि षष्टिर्ब्रह्मर्षयो बलाः पुरतः अभिमुखं यान्ति स्तुवन्ति स्तुतिभिर्विभुम् एवं हि अनाधिनिधनः भगवान् हरिरीश्वरः कल्पे कल्पे स्वमात्मानं व्योह्यलोकानवत्यजः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे आदित्य व्यूह विवरणं नाम 11 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवन स्मरणं गोविंद गोविंद प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।